ॐ श्रीकृष्णपरब्रह्मणे नमः श्रीमद्भगवद्गीता पञ्चमोऽध्यायः कर्मसंन्यासयोगः अर्जुन उवाच संयास कर्मणां कृष्ण पुनर्योग्रेयायत तोरेक तन्मे ब्रूह सुनिम श्रीभगवाच संसकर्मयोग निश्रेययासराबुभ तयो सुकर्म संसत्कर्मयोगो विशिष्यते ज्ञेयसा निच्यासी नएष्टी न कांक्षती निर्दो हिम हि महाबाहो बंधा प्रमुच्य प्रमुच्यते सांख्योग गो पृथक् बालाप्रविदं चिन पण्डिताः एकमप्यासि सम्यक् फलं यत् प्राप्यते स्थानं तद्योगैरपि गम्यते एकं सांख्यं च योगं चाय पश्यति च पश्यति संन्यासस्तु महाबाहो दुःखमाप्तु मयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेनादि गच्छति योगयुक्तो विशुधात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिभ्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्प्रवित् पश्यन् सृण्वन् सृसन् हस्नन् गच्छन् स्वपन् स्वसन् प्रदपन् विसृजन् ब्रह्मणं मन मिशन निमिशन नपि इन्द्रियानिन्द्रियादेशो वर्तन्ता इति धारयन् ब्रह्मण्याधाय कर्माने संगं चत्वा करोति यः लिप््यतेन सपापेना पद्मपत्राम्िवाम्बसा कायेन मनसा बुद्ध्या कैवलैरिन्द्रियैरिपि योगिना कर्म कूर्वंते संगं चत्वात्मबुद्धये युक्तकर्मा फलं त्यक्त्वा शान्ति माप्नोति नैष्ठिकं अयुक्तकामकारेणा फले सत्तो निबध्यते सर्वकर्माणि मनसा संन्यास्यास्ते सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन्न कार्यं नकृत्वत्वं न कर्माणि लोकस्य सुजति प्रभुः न कर्मफल संयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चेवा सुकृतं विबुः अज्ञानेन

तेषामादित्यवज्ञानं प्रकाशयति तत्परं तद्बुद्धया सदात्मान तन्निष्ठा तत्परायणाः गच्छन्त्या पुनरावृत्तिं ज्ञाननिर्दूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि सुनिचैवा स्वपाके च पण्डिता समदर्शिनः इहे वा तैजितः सर्गो येषा साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मा ब्राह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत् प्राप्य चाप्रियं शिरबुद्धिरसं ब्रह्मविद् ब्रह्मविद्ब्रह्मणि स्थितः बाह्य स्पर्शेष्वसत्तात्मा विन्दतात्यात्मनि यत्सुखं सब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते यैः संस्पर्शजा भोगा दुःखयो नय एव ते आद्यन्तवन्तः कौन्तेया न तेषु रमते बुधः सप्नोति हैव सा मूढो प्राचरीराविमोक्षणात् काम क्रोधोद्भवं वेगं सयुक्तः स सुखि नरः योऽन्तरसुखोऽराराम धा तदान्तर्ज्योतिरेवयः स योगि ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं रुषयक्षीणकल्मषा छिन्नद्वेदा यतात्मान सर्वभूता हि ते रताः कामक्रोधावियुक्तानाम् यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तन्ते विदितात्मनां स्पर्शान् कृत्वान् बहुन् बाह्यान् चक्षु चैवान्तरे भ्रुवो प्राणापानौ समो कृत्वा नासाभ्यान्तरचारिणो यतीन्द्रिया मनोबुद्धिमुनिर्मोक्षापरायणः विगतेच्छाभयक्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति इति ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः सर्वं श्री క్రిష్నా